श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि मकुटेषु निविश्य दिक्पतीनां पदमेव प्रतिपद्यरङ्गभर्तुः परिरक्षसि पादुके पदं त्वं वनुभिद्येतगरीयसां प्रभावः जगतामभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नं चरणद्वन्द्वमवैमिरङ्गभर्तुः पदरक्षणिवत्सलानि कामं रघुवीरस्य पदाम्बुजादपि त्वम् यदसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् अभिगम्य मुकुन्दपादुके त्वाम् अपनीतातपवारणैः शिरोभिः हरितां पतयो दुरापमन्यैः अनघच्चायमवाप् नुवन्ति भोगम् अपहायसितासितानुपायान् अरविन्दे क्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिं त्वदसाधारणभोगसाभिलाषाः प्रणमन्ति न वा विधेर्विपाकात् ययिमेरङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवं प्रतीमः अस्त्रभूषणतयैव केवलं विश्वमेतदखिलं बिभर्ति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसह धर्मचारिणीम् पादुके निखिलपातकच्छिदं त्वामशेषजगतामधीश्वरीं भावयामि भरताधिदेवतां चूडाकपालव्यतिशङ्गदोषं विमोचयिष्यन्निव विष्णुपद्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वा त्वयैव नित्यं मणिपादरक्षे राजन्वती सृष्टिरियं प्रजानां स्त्रीराज्यदोषप्रशमाय नूनं निर्दिश्यसे नाथ विशेषणेन बिभर्षि नित्यं मणिपादुके त्वम् विश्वं भरं धाम निजेन भूम्ना तवानुभावश्चुळकीकृतोऽयं भक्तैरजस्रं भवतीं दधानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारां मणिपादुके त्वाम् उत्तं सयन्ति स्वयमुत्तमाङ्गैः शेषासमं शेषगरुत्मदाद्याः मुकुन्दपादाम्बुजधारिणि त्वां मोहादनुत्तं सयतां जनानां मूर्ध्नि स्थिता दुर्लिपयो भवन्ति प्रशस्तवर्णावलयस्तदीयाः भूमिश्रुतीनां भुवनस्य धात्री गुणैरनन्ता विपुला विभूत्या
स्थिरास्वयम्पालयितुं क्षमानः सर्वं सः शौरिपदावनित्वं स्थैर्यं कुलक्षोणिभृतां विधत्से शेषादयस्त्वां शिरसा वहन्ति पदप्रसूता परमस्य पुंसः पृथ्वीमहिम्ना मणिपादुके त्वं दैत्याधिपानां बलिनां किरीटा निक्षेपणं ते यदि नाभ्यनन्दन् रङ्गेशपादावनिरङ्गधाम्नः सोपानतां प्राप्य वहन्त्यमी त्वां शेषो गरुत्मान् मणिपादपीठी त्वं चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वम् अन्यादृशां व्योमसदां पदानि त्वय्यायतन्ते यदिदन्न चित्रम् पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनि त्वं शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका अन्येषु पद्माकमलासनाद्यैः अङ्गेषु रङ्गाधिपतेश्रितेषु पदावनित्वामधिगम्य जातम् पदं मुरारेरधिदैव तन्नः क्षणं सरोजे क्षणपादुके यः कृतातरः किं कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रं भ्रूकिङ्करास्तस्य पुरन्दराद्याः वहन्ति ये माधवपादुके त्वाम् उह्यन्तयेते दिवि निर्विघाताः हंसेन नित्यं शरदप्रभासा कैलासगौरेण ककुद्मता वा रुद्रं श्रितो देवगणः स रुद्रः पद्मासनं सोऽपि च पद्मनाभम् सत्त्वामनन्तो न पुनस्त्वमन्यं क एष पादावनिते प्रभावः परस्य धाम्नः प्रतिपादनार्हां वदन्ति विद्यां मणिपादुके त्वां यतस्तवैवाधिगमे प्रजानां दूरीभवत्युत्तरपूर्वमंहः धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वं वासस्तदीयो मणिपादरक्षे लक्ष्म्याळकामप्यधरीकरोति पदेन विष्णोः किमुतेतरेषां विसृज्य सङ्गं समुपासते त्वां करोषि तान् किं त्वमपेतकामान् कालेन पादावनि सत्यकामान् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदं प्रभावात् अन्वेषयन्त्यागमिकं निधानं मूर्ध्नादधानां मणिपादुके त्वाम्
सीतं वा पुरुषं भवत्या वदन्ति केचित् वयमामनामः त्वामेव साक्षादधिदैवतन्नः मूर्ध्ना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीं मूर्ध्ना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रभावपद्धतिः तृतीया कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।